श्रीगणेश भुजङ्गस्तुतिः श्रियः कार्यसिद्धेर्धियसत्सुकदेव पतिं सज्जनानां गतिं देवतानां नियं तारमन्तस्वयं भासमानं भजे विघ्नराजं भवानी तनोजम् गुणानां सदेशं करिन्द्राननं कृत्तकन्दर्पमानम् चतुर्बाहुयुक्तं चिदानन्दसक्तं भजे विघ्नराजं भवानी तनोजम् जगत्प्राणवीर्यं जनत्राणसौर्यम् सुराभीष्टकार्यं सदाक्षोभ्यधैर्यम् गुणैश्लाघ्यचैर्यं गणाधीशवैर्यं भजे विघ्नराजं भवानी तनोजम् चलद्वक्रतुण्डं चतुर्बाहुदण्डं मदस्राविगम्डं मिलच्चन्द्रखण्डम् कनकं तकाण्डं मुनित्राणशौण्डं भजे विघ्नराजं भवानीतनोजम् निरस्तान्तरायं परि स्तमायं चिदानन्दकायं सदा मत्सहायम् अजस्रानपायं त्वजं चाप्रमेयं भजे विघ्नराजं भवानी तनोजम् वरं चाभयं पाशपुस्तक्षसूत्रं शृणिं बीजपूरं करैः पङ्कजं च दधानं सरोजा सनं शक्तियुक्तं भजे विघ्नराजं भवानी तनोजम् ूषुकारूढमाधारशैक्त्या महा समाराधिताङ्ग्रिं महामातृकाभिः समावृत्य संसेवितं देवताभिः भजे विघ्नराजं भवानी तनोजम् श्रुतीनां शिरोभिस्तुतं पतिं सिद्धिबुद्ध्युर्गतिं भूसुराणां सुराणां वरिष्ठं गणानामधीशं भजी विज्ञराजं भवानी तनोजम् समाराध्यमब्जासनाध्यै समस्तैः फणाभृत्समाभद्रतुण्डं प्रसन्नं भजे विघ्नराजं भवानी तनोजम् लसन्नागकेयूरमं जीरहारं भुजङ्गाधिराजस्पुरकर्णपुरम् कनद्भूतिरुद्राक्षरत्नादिभूषं भजे विघ्नराजं भवानी तनोजम् स्फुरद्व्याघ्रचर्मोत्तरीयोपधानं तुरीयद्वयात्मानुसंधानधुर्यम् तपो योगिवर्यं कृपोदारचैर्यं भजे विघ्नराजं भवानी समस्तम् दिवि ज्योतिषां मण्डलं चात्मान च चा। भजद्भक्तसौभाग्यसिद्ध्यस्तबीजं भजे विघ्नराजं भवानी तनोजम् सदा वासकल्याणपूर्यां निवासं गुरोराज्ञाय कुर्वता भूसुरेण మహాయోగి డు సిద్ధం తి కృతం స్తోత్రమిష్టార్దం తత్పట్వం ఇది శ్రీ సుబ్రహ్మణ్య యోగి కృత శ్రీ భుజంగ స్తుతి సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ గణేశాయ అని కామెంట్ చేయండి